श्रीगुरुभ्यो नमः। हरिः ओं। प्राण इति प्राणः वै एषः यत् उपागुंसुरित्युपागुंसुः यत् उपागुंसुपात्रेणेत्युपागुंसुपात्रेण प्रथमः च उत्तमजित्युत तमः च ग्रहौ गृह्येते इति प्राणमिति प्राणं देव अन्विति प्रयन्तीति प्रायन्ति प्राणमिति प्राणम् अनु उदिति यन्ति प्रजापतिरिति प्रजापतिः वै एषः यत् आग्रेणः प्राण इति प्राणः उपागुंसुरित्युपागुंसुरो पत्नीः प्रजा इति प्राजाः प्रेति जनयन्ति यत् उपागुंसुपात्रेणेत्युपागुंसुपात्रेण पात्नीवतमिति पात्नीवतम् आग्रयणात् गृह्णाति प्रजानामिति प्राजानां प्रजननादेति प्राजननाद तस्मात् प्राणमिति प्राणं प्रजादिति प्राजाः अनुप्रेति जायन्ते देवाः वै इतः जितः पत्नीः सुवर्गमिति सुभागं लोकम् अजिगागुं सन्नते सुवर्गमिति सुभागं लोकं न प्रेति अजानन्नते एतं पात्नीवतमिति पात्नीवतम् अपश्यन् तम् अगृह्णत ततः वै ते स्वर्गमिति सुभागं लोकं प्रेति अजानन् यत् पात्नीवत इति पात्नीवतः गृह्यते स्वर्गस्येति सुभागस्य लोकस्य प्रज्ञात्यादिति प्राज्ञात्यैः सह सोमः न अतिष्ठत स्त्रीभ्यः गृह्यमाणः तं घृतं वज्रं कृत्वा अघ्नन् तं निरिन्द्रियमिति इन्द्रियं भूतम् अगृह्णन् तस्मात् स्त्रियः निरिन्द्रियादितिः इन्द्रियाः अदाजादीरित्यदाय अदीः अपीति पापात् पुंसः उपस्थितरमित्यवस्थितरं वदन्ति यत् घृतेन पात्नीवतमिति पात्नीवतं श्रीणाति वज्रेण देवादेनं वशे कृत्वा गृह्णाति उपयामगृहीत इत्युपयामगृहीतः असीति आह इयं वै उपयामगृहीतजामः तस्मात् इमां प्रजादिति प्राजाः अनुप्रेति जायन्ते बृहस्पतिसुतस्येति बृहस्पतिसुतस्य तेः इति आह ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणा देव अस्मै प्रजा इति प्राजाः प्रेति जनयति इन्दो इति आह रेतः वै इन्दुः रेतः देव तत् दधाति इन्द्रिया वै इति इन्द्रियवः इति आह प्रजादिति प्राजाः वै इन्द्रियं प्रजादिति प्राजाः एव अस्मै प्रेति जनयति अग्ना इति आह अग्निः वै रेतोधा इति रेतः धाः पत्नी वै इति पत्नी वः इति आह मिथुनत्वादेति मिथुनात्वाद सजोर्जसाजोः देवेन त्वष्ट्रा सोमं पिब इति आह त्वष्टा वै पशूनां मिथुनानां रूपकृति रूपकृत रूपं देव पशुर्धाति देवाः वै त्वष्टारम् अधिभागं सन्ने सः पत्नीः प्रेति अपद्यत तं न प्रति प्रेति अयच्छन् तस्मात् अपीति पथ्यं प्रपन्नमिति प्रापन्नं न प्रति प्रेति यच्छन्ति तस्मात् पात्नीवत इति पात्नीवते त्वष्ट्रेः अपीति गृह्यते न साधयति असम्मात् हि प्रजादिति प्राजाः प्रजायन्ते इति प्राजायन्ते न अन्विति वषट् करोति यत् अनुवषट् कुर्यादित्यनुवषट् कुर्यात् रुद्रं प्रजादिति प्राजाः अन्वसृजेदित्यनु अवसृजेत् यत् न अनुवषट् कुर्यादित्यनुवषट् कुर्यात् अशान्तम् अग्निदित्यग्नीत् सोमं भक्षयेत् उपागस्मित्युपागुंसो अन्विति वषट् करोति न रुद्रं प्रजा इति प्राजाः अन्वसृजतीत्यनु अवसृजति शान्तम् अग्निदित्यग्नीत् सोमं भक्षयति अग्निदित्यग्नीत् नेष्टुः उपस्थमित्युपास्थं येति सीता हरिः।